श्री चिन्नमस्ता देवी हृदयं। श्री पार्वती उवाच श्रुतं पूजादिकं सम्यक् भवद्वक्त्राब्ज निःसृतं हृदयं चिन्नमस्तायाः श्रोतुमिच्छामि साम्प्रतं। श्रीमहादेव उवाच नाद्यावधि मया प्रोक्तं कस्यापि प्राणवल्लभे यत्त्वया परिपृष्टोऽहं वक्ष्ये प्रीते तव प्रिये। ओम अस्य श्री चिन्नमस्ता हृदयस्तोत्र महामन्त्रस्य भैरवऋषिः सम्राट् छन्दः चिन्नमस्ता देवता हूं बीजं ओम शक्तिः ह्रीं कीलकं शत्रुक्षयकारणार्थे जपे विनियोगः। अथ करन्यासः ओम ओम अंगुष्ठाभ्यां नमः, ओम हुं तर्जनीभ्यां नमः, ओम ह्रीं मध्यमाभ्यां नमः, ओम क्लीं अनामिकाभ्यां नमः, ओम ऐं कनिष्ठिकाभ्यां नमः, ओम हुं करतलकरपृष्ठाभ्यां नमः। अथ करन्यासः ओम ओम हृदयाय नमः, ओम हुं शिरसे स्वाहा, ओम ह्रीं शिखायै वषट्, ओम क्लीं नेत्रत्रयाय वौषट्, ओम ऐं कवचाय हुं, ओम हुं अस्राय फट्। भूर्भुवः सुबरोमेति दिग्बन्धः ध्यानं रक्ताभां रक्तकेशीं करकमललसत्कर्तृकां कालकन्तीं विच्छिन्नामीत्य मुण्डा सुगरुणबहुलां चक्रधारां पिबन्तीं विघ्ना ब्रौघ्न प्रचण्ड श्वसन समनिभां सेवितां सिद्धसङ्गैः पद्माक्षीं चिन्नमस्तां चलकरदिति चच्छेदिनीं संस्मरामि। वन्देऽहं चिन्नमस्तां तां चिन्नमुण्डधरां परां चिन्नग्रीवोच्चटाच्छन्नां चौमवस्त्रपरिच्छदां सर्वदा सुरसङ्गेन सेविताङ्घ्रिसरोरुहां सेवे सकलसम्पत्यै चिन्नमस्तां शुभप्रदां। यज्ञानां योगयज्ञाय यातु जाता युगे युगे दानवान्तकरीं देवीं चिन्नमस्तां भजामि तां। वैरोचनीं वरारोहां वामधेम विवर्धितां कोटिसूर्यप्रभां वन्दे विद्युद्वर्णाक्षि मण्डितां निजकण्ठोज्ज्वल वक्त्रधारया या मुहुर्मुहुः योगिनी गणसंस्तुत्या तस्याच्चरणमाश्रये। ह्यूमित्येकाक्षरं मन्त्रं यदीयं युक्तमानसः यो जपेत् तस्य विद्वेषी भस्मतां याति तां भजे। हुं स्वाहेति मनुः सम्यगयस्मरत् यार्तिरमान्नरः चिन्नति चिन्नमस्ताया तस्य बाधां नमामि तां। यस्याः कटाक्षमात्रेण क्रूरभूतादयो धृतां दूरे तस्य पलायान्ते चिन्नमस्तां भजामि तां। चितितरपरिरक्षा शान्तारोषा सुदक्षा चलयुतकलकक्षाञ्छेदने शान्तिलक्ष्या चीतिदिति च सुपक्षा चोणिपक्षाच्च शिक्षा जयतु जयतु चाक्षा चिन्नमस्तारिपक्षा। कलिकलुषकलानां कर्तने कर्तृहस्ता सुरकुवलयकाशा मन्दभानुप्रकाशा असुरकुलकला पत्रासि काकालमूर्ति जयतु जयतु काली चिन्नमस्ता कराली। भुवनभरणभूरि भ्राजमानानुभावा भव भव विभवानां भारणोद्भातभूतिः द्विजकुलकमलानां भासिनी भानुमूर्ति इर्भवतु भवतु वाणी चिन्नमस्ता भवानी। मम रिपुगणमासु चेत्तुमुग्रं कृपानं सपदि जननि तीक्ष्णं चिन्नमुण्डं गृहाण भवतु तव यशोलं छिन्दि शत्रून् कलान् मे मम च परिदिशेष्टं चिन्नमस्ते क्षमस्व। चिन्नग्नीवा चिन्नमस्ता चिन्नमुण्डधराक्षता चोदक्षेमकरी स्वच्छा चोणीच्छादनक्षमा वैरोचिनी वरारोहा बलिद्राणप्रहर्षिता बलियोजितपादाब्जा वासुदेव प्रपूजिता इति 12 नामानि चिन्नमस्ता प्रियाणि यः स्मरेत् प्रातः समुत्थाय तस्य नश्यन्ति शत्रवः। यां स्मृत्वा सन्ति सद्यः सकलः सुरगणाः सर्वदा सम्प्रदाढ्याः शत्रूणां सङ्गमाहात्य विशदवदनाः स्वस्थचित्ताः श्रयन्ति तस्याः सङ्कल्पवन्तः सरसिजचरणसन्ततं संश्रयन्ति। साध्या श्रीशादिसेव्या सुफलतु सुतरां चिन्नमस्ता प्रशस्ता हृदयमिति ज्ञात्वा हन्तुमिच्छति योद्विषं कथं तस्याचिरं शत्रुर्नाशमेष्यति पार्वती। यदिच्छेन्नाशनं शत्रोः शीघ्रमेतत् पटे नरः चिन्नमस्ता प्रसन्नापि ददाति फलमीप्सितं शत्रुप्रशमनं पुण्यं समीक्षितफलप्रदम् आयुरारोग्यं चैव पठतां पुण्यसाधनम्। इति श्रीनन्दावर्ते महादेव पार्वती संवादे श्री चिन्नमस्ता हृदयस्तोत्रं सम्पूर्णम्।